जानकीकान्तस्मरणं जय जय राम राम। श्रीसीतालक्ष्मणभरतशत्रुघ्न हनुमत्समेत श्रीरामचन्द्र परब्रह्मणे नमः। सर्गः 14 श्लोका नंबर 21। सतत्र मणिभूमिश्च राजतीश्च मनोरमाः तथा काञ्चन भूमिश्च विचरन् ददृशे कपिः। वापीश्च विविधाकाराः पूर्णाः परमवारिणा महार्हैर्मणिसोपानैरुपपन्नास्ततस्ततः। मुक्ता प्रवालसिकताः स्फाटिकान्तरकुट्टिमाः काञ्चनैस्तरुभिश्चित्रैस्तीरजैरुपशोभिताः। बुद्धपद्मोत्पलवनाश्चक्रवाकोपशोभिताः नत्यूहरुतसङ्घुष्टा हंससारसनादिताः। दीर्घाभिर्द्रुमयुक्ताभिः समन्ततः अमृतोपमतोयाभिः शिवाभिरुपसंस्कृताः। लताशतैरवतताः सन्तानकुसुमावृताः नानागुल्मावृतवनाः करवीरकृतान्तराः। ततोऽम्बुधरसङ्काशं प्रवृद्धशिखरं गिरिं विचित्रकूटं कूटैश्च सर्वतः परिवारितम्। शिलागृहैरवततं नानावृक्षसमावृतम् ददर्श कपिशार्दूलो रम्यं जगति पर्वतम्। ददर्श च नगात्तस्मान्नदीं निपतितां कपिः अङ्कादिव समुत्पत्य प्रियस्य पतितां प्रियां। जले निपतिताग्रैश्च पादपैरुपशोभितां वार्यमाणामिव क्रुद्धां प्रमदां प्रियबन्धुभिः। पुनरावृत्ततोयां च ददर्श स महाकपिः प्रसन्नामिव कान्तस्य कान्तां पुनरुपस्थितां। तस्या दूरात् सपत्न्यो नानाद्विजगणायुताः ददर्श कपिशार्दूलो हनूमान् मारुतात्मजः। कृत्रिमां दीर्घिकां चापि पूर्णां शीतेन वारिणा मणिप्रवरसोपानां मुक्तासिकतशोभितां। विविधैर्मृगसङ्घैश्च विचित्रां चित्रकाननां प्रासादैः सुमहद्भिश्च निर्मितैर्विश्वकर्मणा। काननैः कृत्रिमैश्चापि सर्वतः समलङ्कृताम् ये केचित्पादपास्तत्र पुष्पोपगफलोपगाः। सच्छत्राः सवितर्दीकाः सर्वे सौवर्णवेदिकाः लताप्रतानैर्बहुभिः पर्णैश्च बहुभिर्वृताम्। काञ्चनीं शिंशपामेकां ददर्श स महाकपिः वृतां हेममयीभिस्तु वेदिकाभिः समन्ततः। सोपश्यद्भूमिभागांश्च नगप्रस्रवणानि च सुवर्णवृक्षानपरान् ददर्श शिखिसन्निभान्। तेषां द्रुमाणां प्रभया मेरोरिव महाकपिः अमन्यत तदा वीरः काञ्चनोऽस्मीति सर्वतः। तान् काञ्चनान् वृक्षगणान् मारुतेन प्रकम्पितान् किङ्किणीशतनिर्घोषान् दृष्ट्वा विस्मयमागमत्। सुपुष्पिताग्रान् रुचिरां तरुणाङ्कुरपल्लवान् तामारुह्य महावेगः शिंशपां पर्णसंवृताम्। इतो द्रक्ष्यामि वैदेहीं रामदर्शनलालसाम् इतश्चेतश्च दुःखार्ताम्
सम्पतन्तीं यदृच्छया अशोकवनिका चेयं दृढं रम्या दुरात्मनः चन्दनैश्चम्पकैश्चापि बकुलैश्च विभूषिता इयं च नलिनी रम्या द्विजसङ्घनिषेविता इमां सा राजमहिषी नूनमेष्यति जानकी सा रामा राजमहिषी राघवस्य प्रिया सती वनसञ्चारकुशला ध्रुवमेष्यति जानकी अथवा मृगशावाक्षी वनस्यास्य विचक्षणा वनमेष्यति साद्येह रामचिन्ता सुकर्षिता रामशोकाभिसन्तप्ता सा देवी वामलोचना वनवासरता नित्यमेष्यते वनचारिणी वनेचराणां सततं नूनं स्पृहयते पुरा रामस्य दयिताचार्या जनकस्य सुता सती सन्ध्याकालमनाश्यामा ध्रुवमेष्यति जानकी नदीं चेमां शुभजलां सन्ध्यार्थे वरवर्णिनी तस्याश्चाप्यनुरूपेयमशोकवनिका शुभा शुभायाः पार्थिवेन्द्रस्य पत्नी रामस्य सम्मता यदि जीवति सा देवी ताराधिपनिभानना आगमिष्यति सावश्यमिमां शीतजलां नदीम् एवं तु मत्वा हनुमान् महात्मा प्रतीक्षमाणो मनुजेन्द्रपत्नीम् आवेक्षमाणश्च ददर्श सर्वं सुपुष्पिते पर्णघने निलीनः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 14 सर्गः जानकीकान्तस्मरणं जय जय राम राम।